नमो नमः छात्राः। वयं संवादम् अभिलषामः। संवादस्य पूर्वपीठिका, संवादस्य प्रस्तावना, कथं संवादः आवश्यकः अस्ति, अस्माकं जीवनस्य महत्त्वपूर्णः भागः वर्तते। एवम् अस्माभिः गत अस्माकम् अभ्यासवर्गे अभ्यसितम्। अधुना अस्मिन् अभ्यासवर्गे संवादस्य किञ्चित् अभ्यासं कुर्मः, अधिकम् अभ्यासं कुर्मः। संवादविषये ये विषयाः अधिक उपयोगिनः तेषामपि चर्चां कृत्वा वयं चित्रवर्णनं कथं कुर्यात्, चित्रवर्णनं कस्यापि चित्रस्य कस्यापि घटनायाः वर्णनं यदि वयं कुत्रापि प्रदर्शनस्थले वा पर्यटनस्थले वा ऐतिहासिकस्थलेषु गच्छामः, तत्र कः अपि अस्मान् गैड् रूपेण, दिशादर्शकरूपेण, तत्र घटनासूचकरूपेण कः अपि मनुष्यः मिलति, सः सर्वम् अस्माकं पुरतः शब्दरूपेण चित्रितं करोति। ततः कथं करणीयं? यदि कः अपि चित्रम् अस्माकं पुस्तके वा अस्माकम् अभ्यासे प्रश्नपत्रिकायाम् आगच्छति, तदा कथं तस्य वर्णनं करणीयं? यदि वयं बाल्यकाले वा अस्माकं जीवने कदाचित् चित्रग्राहकेन चित्रं वा फोटो पिक्चर् इति गृह्णामः, तस्य वर्णनं कुर्वन् समये किं किम् उपयोगं भवति, कस्य शब्दस्य उपयोगं कुर्यात्, कस्य न कुर्यात्, एतादृशी चर्चा अस्माभिः उपयुक्ता भविष्यति। तर्हि अद्य संवादं किञ्चित्, चित्रवर्णनम् अधिकम् इति अस्माकं विषयः अस्ति। तर्हि यूयं सर्वे सिद्धाः स्तः इति चिन्तयामि च अस्माकम् अभ्यासवर्गस्य प्रक्रियां प्रारम्भं करोमि। सम्यक् अस्ति न वा? उत्तरतः सम्यक् अस्ति न वा? आम् इति। अधुना हस्तं प्रदर्श्य सन्दर्शनं यच्छतु। किमस्ति अत्र? मौनमस्ति वा? नास्ति न? तर्हि वदतु। अधुना संवादम् अस्माभिः पठितम्। अत्र उत्तरम् एकं द्वितीयं संवादं वर्तते, तद् युष्माकं कृते अपि अहं पठामि। नमस्ते श्रीमन्, अहं नागपुर नगरं गन्तुमिच्छामि। अहं कुत्र गन्तुमिच्छामि? अत्र लिखितमस्ति, पश्यतु। नागपुर। नमस्ते श्रीमन्, अहं नागपुर नगरं गन्तुमिच्छामि। नागपुर नगरं। तर्हि रेलयानेन गन्तुमिच्छामि, कृपया चिट्टिका यच्छ देहि। केन रेलयानेन गन्तुमिच्छसि? पुणे नागपुर गरीब रथ रेलयानेन गन्तुमिच्छामि। चिटिका विक्रेता, एषा चिटिका 30 रूप्यकाणि देहि। 30 रुपये, 30 रुपीस्, 30 रूप्यकाणि देहि। गिव् मी 30 रुपीस्। शुभं, गृह्यताम्। स्वीकरोतु। गृह्यतामिति स्वीकरोतु। श्रीमन्, एतस्य रेलयानस्य समयः कः अस्ति? एतद् रेलयानं प्रातः 6 वादने किं गच्छति? नागपुरनगरं, पुणेनगरात् नागपुरनगरं गच्छति। शुभं, धन्यवादः। एवं प्रकारेण अत्र एकं संवादं पुनः अस्माभिः पठितं। पश्यन्तु जनाः, कदाचित् प्राचीनकालस्य कथासु दुर्योधन भीमस्य संवादः, अर्जुनकर्णयोः संवादः, रावणयोः संवादः, परस्परशत्रूणां
परस्पर मित्राणां संवादः, भ्रातॄणां पुत्राणां, प्रियकरः प्रेयसीनां संवादः, एते सर्वे संवादाः तेषाम् अभिव्यक्ति महत्वपूर्णा। मेघदूत काव्ये किं वदति? कालिदासः वदति गच्छ कश्चित् कांता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापे नास्तं गमित महिमा वर्षभोग्येन भर्तु। किमस्ति? सः संवादं करोति केन सह? मेघेन सह। आकाशमार्गे गच्छन् मेघः अस्ति, सः यक्षः, शापितः यक्षः। कुबेरेण शापं दत्तं, तदा शापितः यक्षः रामगिर्याम् आश्रमं कृत्वा तत्र तिष्ठति। स पश्यति अधुना मेघः हिमालयं प्रति गच्छति, तत्र तस्य भार्या वसति। तं सन्देशं प्रेषयितुं सः मेघमेव सम्भाषते च स्वमनोभावान् तं कथयति। अतीव मनोहरं चित्रमस्ति तत्। शकुन्तलायाः वृक्षैः सह संवादः अतीव प्रसिद्धः। सेयं याति शकुन्तलापतिगृहं सर्वैः अनुज्ञायतां। शकुन्तला वदति यूयं सर्वे मम भ्रातराः, अतएव युष्मान् अहम् अनुज्ञाम् इच्छामि, अनुज्ञाम् अहम् अभिलषे यत् यूयं सर्वे मां गच्छ इति कथयन्तु। अहो तेषां मनोभावः, ये वृक्षराजीन् अपि, वृक्षान् वनस्पतीन् अपि, प्राणीन् निर्जीव पदार्थान् अपि सजीवीकृत्वा ते जनाः तैः सह सम्भाषन्ते। सम्भाषणं मानवस्य विशेषः अधिकारः अस्ति। अतएव सर्वदैव किमपि संवदनीयं, विवादं न करणीयम्। अधुना संवादस्य कृते पुनः एकवारं वदामि। विषयनिर्णयः भवेत्, विषयसम्बन्धी शब्दसङ्ग्रहः भवेत्, सुसूत्रं वाक्यरचना लघुरचना भवेत्, सुभाषितानाम् आधारः अपि भाषणस्य वा संवादस्य विशेषता वर्धते। तन्मध्ये प्रश्नानुसारम् उत्तराणि, उत्तरानुसारं प्रश्नानि, असर्टिव्, अफर्मेटिव्, इंट्रोगेटिव्, एतादृशं प्रश्नोत्तररूपं संवादम् अधिकं प्रासादिकं च रिलिवेंट भवति। आम्, मास्तु, न, अस्तु, भवतु एतादृशैः शब्दैः संवादस्य अभिव्यक्ति सत्यं भवति, योग्यं भवति। तत्पश्चात् अत्र ऐ, अरे एते संबोधनशब्दाः अपि लिखिताः सन्ति। तर्हि मित्राणि, अधुना नवीनं कार्यम् अधिगृह्णाम, स्वीकुर्मः। तदस्ति अस्माकं चित्रवर्णनम्। अत्र एकं चित्रमस्ति रक्षाबन्धनस्य। कल्पनां करोतु, यस्य समीपे पुस्तकं नास्ति ते अपि रक्षाबन्धनं जानन्ति। किं भवति रक्षाबन्धने? एका भगिनी आगच्छति, तस्याः हस्ते हरिद्रा, कुङ्कुमम्, आरार्तिकं दीपं, सर्वं मिष्टान्नं च अन्यत् सुवर्णमुद्राः वा सुवर्ण अङ्गुलीयकम् इत्यादि भवति। सः करदोरकमपि, मेखलाबन्धनमपि आनयति च अस्माकं स्वागतं करोति, आसनं स्थापयति। आसनस्य चतुर्षु परितः सर्वत्र रङ्गावली सा निर्माति। सा भगिनी अतीव उत्साहिता, सा प्रसन्ना अस्ति। केवलं धनप्राप्त्यर्थं न, उपहारप्राप्त्यर्थं न, परन्तु भ्राता अद्य मम कृते एव तस्य दिनम् इति सा चिन्तयति। अस्ति न वा? सर्वे जनाः अनुभूतिपूर्णाः दृश्यन्ते अधुना। तेषां मुखेषु किञ्चित् हास्यं, किञ्चित् अनुभवं दृश्यते। इति भगिन्यः अपि यूयं सर्वे अपि चिन्तयन्तु कथम् आनन्दस्य दिवसः अस्ति रक्षाबन्धनस्य। तत्र सर्वत्र नवीनवस्त्राणाम् आदानं प्रदानं भवति, मिष्टान्नभोजनं भवति, आवाहनं, खेलाः भवन्ति,
सर्वत्र आनन्दमङ्गलमयं भवति इति। रक्षाबन्धनस्य दिवसः अतीव विशेषः। भारतीयसंस्कृत्यां रक्षाबन्धनस्य उत्सवेन मानवजीवनस्य सर्वश्रेष्ठ आविष्कारः तत्र प्राप्तः। तत्र श्रावणपौर्णिमा भवति न वा? श्रावणपौर्णिमायाम् एतादृशम् उत्सवं सम्पद्यते सर्वेषु गृहेषु। अत्र जातिविषयक धर्मविषयक केऽपि विचाराः न सन्ति। यदि एका स्त्री एकं पुरुषं भ्रातृरूपेण च पुरुषः भगिनीरूपेण परस्परं नमस्कृतवन्ति, तत्तु मानवजीवनस्य श्रेष्ठा विकासावस्था वर्तते। अत्र निबन्धम्, अत्र चित्रं दर्शयामि। चित्रमस्ति, पश्यन्तु। अत्र चित्रं किम् अस्ति? एका भगिनी भ्रातरं रक्षां बध्नाति। अस्तु, तर्हि अत्र लिखितमस्ति रक्षाबन्धनं। रक्षाबन्धनस्य इदं चित्रं। भ्राता आसने उपविष्टः, तस्य समीपे किमस्ति? उपहारः वर्तते। उपहारः तस्य समीपे वर्तते। भगिनी रक्षासूत्रं हस्ते गृहीत्वा तिष्ठति। सा तत् सूत्रं भ्रातुः हस्ते बद्धुं सिद्धा। बद्धुम् इति बध प्लस तुम, बद्धुं तुमन्त अव्यय अस्ति। पूर्वम् अस्माभिः पठितं तुम कर्तुं दातुं। बद्धुं सा तत्र सिद्धा अस्ति। शी इज रेडी विथ हर होली थ्रेड टू टाई अप her brother's hand, her wrist. माता आनंदेन पश्यति। अत्र द्वारि माता तिष्ठति। सा पश्यति भ्रातृभगिन्ययोः संवादं पश्यति, तयोः विनोदं पश्यति च हृदय अतीव आनन्दितः भवति। तर्हि पीठे दीपस्थालिका स्थापिता। पीठे इति उच्चासनं किमपि अस्ति। उच्चासने दीपस्थालिका स्थापिता। पृष्ठतः भित्तिकाचित्रं सुखासन्दमपि दृश्यते। सुखासन्दमिति तत्र सुखासन्द इति अस्ति न वा? सोफा सेट् वर्तते। चित्रमपि अस्ति, भित्तिकाचित्रमस्ति, एते दृश्यते। दृश्यमध्ये सर्वम् अस्ति। चित्रस्य वर्णनं करणीयं। एवं आसनं परितः रङ्गावलिः आलिखिता अस्ति। अत्र कया आलिखिता रङ्गावली? अतीव आनन्देन स्वसा भ्रातुः पूजनार्थं सर्वां सिद्धतां करोति। भ्रातुः मंगलमय निरामय जीवनस्य प्रार्थनाम् ईश्वरं करोति। सा स्वस्याः कृते किमपि न याचते, केवलं भ्रातुः प्रसन्नता। तस्य मस्तके तिलकं करोति। तिलकेन बुद्धिपूजनं भवति। सा संदेशं ददाति, यथा त्वं मां पश्यति, यथा त्वं मां प्रति पश्यति, तादृशमेव तथैव सर्वान् भगिनीन् पश्यतु। एवं संदेशं सा ददाति। तस्य अनुकरणं मानवजीवनस्य विशालता एव सिद्धयति। अतएव एतादृशाः उत्सवाः अस्माकम् उत्साहवर्धकाः च परस्परं भाववर्धकाः च मानवतायाः उपकारकाः सन्ति। अस्माकं ऋषिमुनिभिः तस्य दिग्दर्शनं कृतं। तत्तु अस्माकं भारतीयजीवनस्य वा विश्वजीवनस्य सर्वश्रेष्ठा धारणा वर्तते। तस्यां संस्कृतिः अस्ति। केवलं प्रदर्शनं नास्ति, केवलम् उत्साहस्य पाण्डित्यस्य वा विदूषकस्य इव प्रदर्शनं नास्ति। तत्तु संस्कृतिपूर्णं कार्यमस्ति, उद्देशपूर्णं तद् वर्तते। तत्पश्चात् अन्यत् चित्रमस्ति, पश्यन्तु। मञ्जूषायाः पठनं करिष्यामः। विषयं किमस्ति तदपि पठामः। अधुना अत्र लिखितमस्ति विषयनिर्णयः। अत्र चित्रे अपि विषयं
अवधारितव्यं। पश्यन्तु किमस्ति चित्रे एकं स्थानमस्ति। किं स्थानमस्ति? वृक्षस्य अधः, क्षमस्व, वृक्षस्य अधः एकम् उपस्थितिस्थानं वर्तते। तत्र वृक्षाः दूरं तिष्ठन्ति। नागपुर बस् स्थानकम् इति तत्र लिखितमस्ति। तत्र मार्गे द्विचक्रिका चलति, त्रिचक्रिका अपि चलति। कः अपि विक्रेता बालिकां कस्यां कामपि भगिनीं पुरुषं च किमपि वदति। तत्र बसयानमपि तत्र वर्तते, प्रतीक्षमानः अस्ति। बस स्थानकस्य एतत् चित्रं। बस स्थानके यात्रिकाः बसयानं प्रतीक्षन्ते। सर्वे जनाः प्रतीक्षारताः अत्र चित्रे। तत्र द्वे महिले, एका बालिका एकः पुरुषः च तिष्ठन्ति। नैके जनाः सन्ति, अतः एव तिष्ठन्ति। विक्रेता कर्कटीः विक्रयति, विक्रीणीते। बालिका किं पश्यति? बालिका विक्रेतारं पश्यति। पार्श्वे किमस्ति? पार्श्वे महिलायाः वृक्षाः सन्ति। पार्श्वे मार्गे द्विचक्रिका त्रिचक्रिका च धावतः ते सर्वे धावन्ति, चलन्ति न। अस्माभिः पठितम्। एकस्याः महिलायाः समीपे एकम् अपत्यं विद्यते। माता अपत्याय विमानम् उपरि विमानं गच्छति। पश्यतु, आकाशे विमानं दर्शयति। एवम् अस्माकम् अद्यतन अभ्यासवर्गे चित्रवर्णनं कथं करणीयं, चित्रवर्णने चित्रे यद्यद् दत्तमस्ति तस्य मञ्जूषातः शब्दान् चित्वा योग्यस्थाने योग्यशब्दानाम् उपयोगं कुर्मः च चित्रस्य पूर्णवर्णनं कुर्मः। यदि केवलं चित्रं दत्तं स्यात् तर्हि लघुलघुवाक्यानां शब्दानां चयनं च लघुलघुवाक्यानां निर्मितिः कुर्यात्। अधुना 2-3 अभ्यासवर्गेषु अस्माभिः वाक्यरचनायाः अपि विचारं कृतं। तथैव वाक्यरचना कर्तव्या। सर्वेषां प्रसङ्गानां चित्राणां च तन्मध्ये विशिष्टतानां लेखनं कुर्यात् च। एवं प्रकारेण संवादमाध्यमेन, निबन्धमाध्यमेन, चित्रवर्णनस्य माध्यमेन वाक्यरचनानाम् आविष्कारः भवति। अहं पूर्वमेव कथितमासं यत् विनोदरूपेण वा चित्रपट वा दूरदर्शनस्थले किमपि तत्र कार्यक्रमः प्रवर्तते चेत् तस्य वर्णनमपि वयं संस्कृते यदि लघुलघुभाषायां लघुलघुवाक्यानां साहाय्येन कुर्मः तर्हि भाषाविकासः अपि भवति च। सुसूत्रं सम्यक् विषयप्रवेशः च विषयस्य सम्प्रेषणं भवति। एवमेव आशास्ये यद् यूयं सर्वे जनाः एतस्य अभ्यासं कुरुथ च पुनः आगत्य वयं नवीनं विषयं गृहीत्वा संवदामः। तावत् धन्यवादः। शुभं मङ्गलमस्तु। जयतु संस्कृतम्।